चरकसंहिता चिकित्सास्थानम् अष्टादशोऽध्यायः कासचिकित्सितम्। अथातः कासचिकित्सितं व्याख्यास्यामः इति स्माह भगवान् आत्रेयः। तपसा यशसा धृत्या धिया च परयान्वितः आत्रेयः कासशान्त्यर्थं प्राह सिद्धैः चिकित्सितम्। वातादिजास्त्रयो ये च क्षतजः क्षयजस्तथा पञ्चैते स्युर्नृणां कासा वर्धमानाः क्षयप्रदाः। पूर्वरूपं भवेत्तेषां शूकपूर्णगलास्यता कण्ठे कण्डूश्च भोज्यानामवरोधश्च जायते। अधः प्रतिहतो वायुरूर्ध्वस्रोतः समाश्रितः उदानभावमापन्नः कण्ठे सक्तस्तथोरसि आविश्य शिरसः खानि सर्वाणि प्रतिपूरयन् आभञ्जन्नाक्षिपन् देहं हनुमन्ये तथाक्षिणी नेत्रे पृष्ठमुरः पार्श्वे निर्भुज्य स्तम्भयंस्ततः शुष्को वा सकफो वापि कसनात् कास उच्यते। प्रतिघातविशेषेण तस्य वायोः सरंहसः वेदनाशब्दवैशिष्ट्यं कासानामुपजायते। रूक्षशीतकषायाल्पप्रमितानशनं स्त्रियः वेगधारणमायासो वातकासप्रवर्तकाः हृत्पार्श्वोरः शिरःशूलस्वरभेदकरो भृशं शुष्कोरः कण्ठवक्रस्य हृष्टलोम्नः प्रताम्यतः निर्घोषदैन्यस्तननदौर्बल्यक्षोभमोहकृत् शुष्ककासः कफं शुष्कं कृच्छ्रान्मुक्त्वाल्पतां व्रजेत्। स्निग्धाम्ललवणोष्णैश्च भुक्तपीतैः प्रशाम्यति ऊर्ध्ववातस्य जीर्णेन्ने वेगवान् मारुतो भवेत्। कटुकोष्णविदाह्यम्लक्षाराणामतिसेवनं पित्तकासकरं क्रोधः सन्तापश्चाग्निसूर्यजः पीतनिष्ठीवनाक्षित्वं तिक्तास्यत्वं स्वरामयः उरोधूमायनं तृष्णा दाहो मोहो रुचिर्भ्रमः प्रततं कासमानश्च ज्योतिंषीव च पश्यति श्लेष्माणं पित्तसंसृष्टं निष्ठीवति च पैत्तिके गुर्वभिष्यन्दिमधुरस्निग्धस्वप्नाविचेष्टनैः वृद्धश्लेष्मानिलं रुद्ध्वा कफकासं करोति हि मन्दाग्नित्वारुचिच्छर्दिपीनसोत्क्लेशगौरवैः लोमहर्षास्य माधुर्यक्लेदसंसदनैर्युतम् बहुलं मधुरं स्निग्धं निष्ठीवति घनं कफं कासमानो ह्यरुग्वक्षः सम्पूर्णमिव मन्यते। अतिव्यवायभाराध्वो युद्धाश्वगजविग्रहैः रूक्षस्योरः क्षतं वायुर्गृहीत्वा कासमावहेत्। स पूर्वं कासते शुष्कं ततः स्ठीवेत् स शोणितं कण्ठेन रुजतात्यर्थं विरुग्णेनेव चोरसा सूचीभिरिव तीक्ष्णाभिस्तुद्यमानेन शूलिना दुःखस्पर्शेन शूलेन भेदपीडाभितापिना पर्वभेदज्वरश्वासतृष्णावैश्वर्यपीडितः पारावत इवाकूजन् कासवेगात् क्षतोद्भवात् विषमासात्म्यभोज्यातिव्यवायाद्वेगनिग्रहात् गृणीनां शोचतान् नॄणां व्यापन्नेऽग्नौ त्रयो मलाः कुपिताः क्षयजं कासं कुर्युर्देहक्षयप्रदं दुर्गन्धं हरितं रक्तं स्ठीवेत् पूयोपमं कफम् स्थानादुत्कासमानश्च हृदयं मन्यतेच्युतम् अकस्मादुष्णशीतार्तो बहुवाशी दुर्बलः कृशः
स्निग्धाच्छमुखवर्णत्वक् श्रीमद्दर्शनलोचनः पाणिपादतलैः श्लक्ष्णैः सततासूयको गृणी ज्वरो मिश्राकृतिस्तस्य पार्श्वरुक्पीनसो रुचिः भिन्नसंहतवर्चस्त्वं स्वरभेदो निमित्ततः इत्येष क्षयजः कासः क्षीणानां देहनाशनः साध्यो बलवतां वा स्याद् याप्यस्त्वेवं क्षतोत्थितः नवौ कदाचित् सिद्ध्येतामेतौ पादगुणान्वितौ स्थविराणां जराकासः सर्वो याप्यः प्रकीर्तितः त्रीन् साध्यान् साधयेत् पूर्वान् पथ्यैर्याप्यांश्च यापयेत् चिकित्सामत ऊर्ध्वं तु शृणुकासनिबर्हिणीम् रूक्षस्यानिलजं कासमादौ स्नेहैरुपाचरेत् सर्पिर्भिर्बस्तिभिः पेयायूषक्षीररसादिभिः वातघ्नसिद्धैः स्नेहाद्यैर्धूमैर्लेहैश्च युक्तितः अभ्यङ्गैः परिषेकैश्च स्निग्धैः स्वेदैश्च बुद्धिमान् बस्तिभिर्बद्धविड्वातं शुष्कोर्ध्वैश्चोर्ध्वभक्तिकैः घृतैः सपित्तं सकफञ्जयेत् स्नेहविरेचनैः कण्टकारी गुडूचीभ्यां पृथक् 30 फलाद्रसे प्रस्थः सिद्धो घृताद्वात कासनुद्वह्निदीपनः इति कण्टकारी घृतम् पिप्पलीमूल चौव्यचित्रकनागरैः धान्यपाठावचारास्ना यष्ट्याह्व क्षारहिङ्गुभिः कोलमात्रैर्घृतप्रस्थाद्दशमूलीरसाढके सिद्धाच्चतुर्थिकां पीत्वा पेयामण्डं पिबेदनु तच्छ्वासकासहृत्पार्श्वग्रहणीदोषगुल्मनुत् पिप्पल्याद्यं घृतञ्चैतदात्रेयेण प्रकीर्तितम् इति पिप्पल्यादिघृतम् त्र्यूषणं त्रिफलान् द्राक्षां काश्मर्याणि परूषकं द्वे पाठे देवदारवृद्धिं स्वगुप्तां चित्रकं शटीं ब्राह्मीं तामलकीं मेदां काकनासां शतावरीं त्रिकण्टकं विदारीं च पिष्ट्वा कर्षसमं घृतात् प्रस्थं चतुर्गुणे क्षीरे सिद्धं कासहरं पिबेत् ज्वरगुल्मारुचिप्लीह शिरोहृत्पार्श्वशूलनुत् कामलार्शो नीलाष्ठीला क्षतशोषक्षयापहं त्र्यूषणं नाम विख्यातमेतद्घृतमनुत्तमम् इति त्र्यूषणाद्यं घृतम् द्रोणेपां साधयेद्रास्नान् दशमूलीं शतावरीं पलिकां मणिकांशांस्तु कुलत्थान् बदरान् यवान् तुलार्धं चाजमांसस्य पादशेषेण तेन च घृताढकं समक्षीरैः जीवनीयैः फलोन्नितैः सिद्धं तद्दशभिः कल्कैर्नस्यपानानुवासनैः समीक्ष्य वातरोगेषु यथावस्थं प्रयोजयेत् पञ्चकासान् शिरःकम्पं शूलं वंक्षणयोनिजं सर्वाङ्गैकाङ्गरोगांश्च सप्लीहोर्ध्वानिलां जयेत् इति रास्ना घृतम् विडङ्गन्नागरं रास्ना पिप्पली हिङ्गुसैन्धवं भार्गीक्षारश्च तच्चूर्णं पिबेद्वा घृतमात्रया सकफे निलजे कासे श्वासहिक्का हताग्निषु द्वौ क्षारौ पञ्चकोलानि पञ्चैव लवणानि च शटीनागरकोदीच्य कल्कं वा वस्त्रगालितं पाययेत घृतोन्मिश्रं वातकासनिबर्हणम् दुरालभां शटीं द्राक्षां शृङ्गवेरं सितोपलां लीह्यात् कर्कटशृङ्गे च कासे तैलेन वातजे दुस्पर्शां पिप्पलीं मुस्तं भार्गीं कर्कटकीं शटीं पुराणगुडतैलाभ्यां चूर्णितं वापि लेहयेत् विडङ्गं सैन्धवं कुष्ठं
व्योषं हिङ्गुमनःशिलां मधुसर्पिर्युतं कासहिक्काश्वासै जयेल्लिहन् चित्रकं पिप्पलीमूलं व्योषं हिङ्गुदुरालभां शटीं पुष्करमूलै च श्रेयसीं सुरसां वचां भार्गीं छिन्नरुहां रास्नां शृङ्गीन् द्राक्षां च कार्षिकान् कल्कान् अर्धतुलाक्वाथे निदिग्ध्याः फलविंशतिं दत्त्वा मत्स्यण्डिकायाश्च घृताच्च कुडवं पचेत् सिद्धं शीतं पृथक् क्षौद्र पिप्पलीकुडवान्वितं चतुष्पलं तुगाक्षीर्याश्चूर्णितं तत्र दापयेत् लेहयेत् कासहृद्रोग श्वासगुल्मनिवारणम् इति चित्रकादिलेहः दशमूलीं स्वयंगुप्तां शङ्खपुष्पीं शटीं बलां हस्तिपिप्पल्यपामार्गपिप्पलीमूलचित्रकान् भार्गीं पुष्करमूलै च विपलांशै यवाढकं हरितकी शतै चैकै जले पैचाढके पचेत् यवैस्विन्नैः कषायन्तं पूतं तच्चाभयाशतं पचेद्गुडतुलान् दत्त्वा कुडवै च पृथग् घृतात् तैलात् सपिप्पलीचूर्णात् सिद्धशीते च माक्षिकात् लीयाद्वे चाभये नित्यमतः खादेद्रसायनात् तद्वलीपलितं हन्ति वर्णायुर्बलवर्धनं पैञ्चकासान् क्षयं श्वासं हिक्काञ् च विषमज्वरम् हन्यात्तथार्षो ग्रहणी हृद्रोगारुचिपीनसान् अगस्त्यविहितं श्रेष्ठं रसायनमिदं शुभम् इति अगस्त्यहरीतकी सैन्धवं पिप्पलीं भार्गीं शृङ्गवेरं दुरालभां दाळिमाम्लेन कोष्णेन भार्गीनागरमम्बुना पिबेत् खदिरसारं वा मदिरादधिमस्तुभिः अथवा पिप्पलीकल्कं घृतभृष्टं ससैन्धवम् शिरसः पीडने स्रावे नासाया हृदि ताम्यति कासप्रतिष्यायवतान् धूमं वैद्यः प्रयोजयेत् दशाङ्गुलोन्मितान्नाडीमथवाष्टाङ्गुलोन्मितां शरावसम्पुटच्छिद्रे कृत्वा जिह्वां विचक्षणः वैरेचनं मुखेनैव कासवान् धूममापिबेत् तमुरः केवलं प्राप्तं मुखेनैवोद्वमेत् पुनः सह्यस्य तैक्ष्ण्याद्विच्छिद्य श्लेष्माणमुरसि स्थितं निष्कृष्य शमयेत् कासं वातश्लेष्मसमुद्भवम् मनःशिलालमधुकमांसीमुस्तेङ्गुदैः पिबेत् धूमं तस्यानुचक्षीरं सुखोष्णं सगुडं पिबेत् एष कासान् पृथग् दोष सन्निपातसमुद्भवान् धूमो हन्यादसंसिद्धानन्यैर्योगशतैरपि प्रपौण्डरीकं मधुकं शार्ङ्गेष्टां समनःशिलां मरिचं पिप्पलीं द्राक्षामेलां सुरसमैजरीम् कृत्वा वर्तिं पिबेद्धूमं क्षौमचेलानुवर्तितां घृताक्तमनुचक्षीरं गुडोदकमथापि वा मनःशिलैलामरिचक्षाराञ्जनकुटन्नटैः वंशलेखनसेव्यालक्षौमलक्तकरोहिषैः पूर्वकल्पेन धूमोऽयं सानुपानो विधीयते मनःशिलाले तद्वच्च पिप्पलीनागरैः सह त्वगैङ्गुदी बृहत्यौ द्वे तालमूली मनःशिला कार्पासास्त्यश्वगन्धा च धूमः कासविनाशनः ग्राम्यानूपौदकैः शालीयवगोधूमषष्टिकान् रसैर्माशात्मगुप्तानां यूषैर्वा भोजयेद्धितान्
यवानी पिप्पली बिल्व मध्यनागरचित्रकैः रास्नाजाजी पृथक्पर्णी पलाशषटिपौष्करैः स्निग्धाम्ललवणां सिद्धां पेयामनिलजे पिबेत् कटीहृत्पार्श्वकोष्ठार्ति श्वासहिक्काप्रणाशिनीम् दशमूलरसे तद्वत्पञ्चकोलगुडान्वितां सिद्धां समतिलां दद्यात् क्षीरे वापि ससैन्धवाम् मात्स्यककुटवाराहैरामिषैर्वा घृतान्वितां सिद्धां ससैन्धवां पेयां वातकासी पिबेन्नरः वास्तुको वायसी शाकं मूलकं सुनिषण्णकं स्नेहास्तैलादयो भक्ष्याः क्षीरेक्षुरसगौडिकाः दध्यारनालाम्लफलप्रसन्नापानमेव च शस्यते वातकासे तु स्वाद्वम्ललवणानि च इति वातकासचिकित्सा पैत्तिके सकफे कासे वमनं सर्पिषाहितं तथा मदनकाश्मर्यमधुकक्वथितैर्जलैः यष्ट्याह्वफलकल्कैर्वा विदारीक्षुरसायुतैः हृतदोषस्ततः शीतं मधुरं च क्रमं भजेत् पैत्ते तनुकफे कासे त्रिवृतां मधुरैर्युतां दद्याद्घनकफे तिक्तैर्विरेकार्थे युतां भिषक् स्निग्धशीतस्तनुकफे रूक्षशीतः कफे घने क्रमः कार्यः परं भोज्यैः स्नेहैर्लेहैश्च शस्यते शृङ्गाटकं पद्मबीजं नीलीसाराणि पिप्पलीमुस्तयष्ट्याह्व द्राक्षामूर्वा महौषधम् लाजामृतफला द्राक्षा त्वक्षीरी पिप्पलीसिता पिप्पली पद्मकद्राक्षा बृहत्याश्च फलाद्रसः खर्जूरं पिप्पलीवांशी श्वदंष्ट्रा चेति पञ्चते घृतक्षौद्रयुता लेहाः श्लोकार्धैः पित्तकासिनाम् शर्कराचन्दनद्राक्षा मधुधात्रीफलोत्पलैः पैत्ते समुस्तमरिचः सकफे सघृतो निले मृद्वीकार्धशतं 30 पिप्पलीः शर्करापलं लेहयेन्मधुना गोर्वा क्षीरपञ्च शकृद्रसम् त्वगेला व्योषमृद्वीका पिप्पलीमूलपौष्करैः लाजामुस्तषटीरास्ना धात्रीफलबिभीतकैः शर्कराक्षौद्रसर्पिर्भिर्लेहः कासविनाशनः श्वासं हिक्कां क्षयं चैव हृद्रोगं च प्रणाशयेत् पिप्पल्यामलकन्द्राक्षाल्लाक्षाल्लाजां सितोपलां क्षीरे पक्त्वा घनं शीतं लीयात् क्षौद्राष्टभागिकम् विदारीक्षुमृणालानां रसान् क्षीरं सितोपलां पिबेद्वा मधुसंयुक्तं पित्तकासहरं परम् मधुरैर्जाङ्गलरसैः श्यामाकयवकोद्रवाः मुद्गादियूषैः शाकैश्च तिक्तकैर्मात्रया हिताः घनश्लेष्मणि लेहास्तु तिक्तका मधुसंयुताः शालयः स्युस्तनुकफे षष्टिकाश्च रसादिभिः शर्कराम्भोनुपानार्थं द्राक्षेक्षूणां रसाः पयः सर्वं च मधुरं शीतमविदाहि प्रशस्यते काकोली बृहती मेदायुग्मैः सवृषनागरैः पित्तकासे रसान् क्षीरं यूषांश्चाप्युपकल्पयेत् शरादिपञ्चमूलस्य पिप्पलीद्राक्षयोस्तथा कषायेण श्रुतं क्षीरं पिबेत् स मधुशर्करम् स्थिरासिता पृश्निपर्णी श्रावणी बृहतीयुगैः जीवकर्षभकाकोली तामलक्युरुध्यजीवकैः श्रुतं पयः पिबेत् कासी ज्वरी दाही क्षतक्षयी तज्जं वा साधयेत् सर्पिः
स क्षीरेक्षु रसं भिषक्। जीवकाद्यैर्मधुरकैः फलैश्चाभिषुकादिभिः कल्कैस्त्रिकार्षिकैः सिद्धे पूतशीते प्रदापयेत्। शर्करा पिप्पलीचूर्णं त्वक्षीर्यामरिचस्य च शृङ्गाटकस्य चावाप्य क्षौद्रगर्भान् फलोन्मितान्। गुडान् गोधूमचूर्णेन कृत्वा खादेद्धिताशनः शुक्रासृग्दोषशोषेषु कासे क्षीणक्षतेषु च। शर्करा नागरोदीच्यं कण्टकारीं शटीं समं पृष्ट्वा रसं पिबेत्पूतं वस्त्रेण घृतमूर्च्छितम्। महिष्यजाविगोक्षीरधात्रीफलरसैः समैः सर्पिः सिद्धं पिबेद्युक्त्या पित्तकासनिबर्हणम् इति पित्तकासचिकित्सा। बलिनं वमनैरादौ शोधितं कफकासिनं यवान्नैः कटुरूक्षोष्णैः कफघ्नैश्चाप्युपाचरेत्। पिप्पलीक्षारिकैर्यूषैः कोलत्थैर्मूलकस्य च लघून्यन्नानि भुञ्जीत रसैर्वा कटुकान्वितैः। धान्वबैलरसैः स्नेहैस्तिलसर्षपबिल्वजैः मध्वं लोष्णाम्बुतक्रं वा मद्यं वा निगदं पिबेत्। पौष्करारग्वधं मूलं पटोलन्तैर्निशास्तितं जलं मधुयुतं पेयं कालेष्वन्नस्य वा त्रिषु। कट्फलं कतृणं भार्गीं मुस्तन्धान्यं वचाभये शुण्ठीं पर्पटकं शृङ्गीं सुराह्वै च श्रुतै जले। मधुहिङ्गुयुतं पेयं कासे वातकफात्मके कण्ठरोगे मुखे शूने श्वासहिक्काज्वरेषु च। पाठां शुण्ठीं शटीं मूर्वां गवाक्षीं मुस्तपिप्पलीं पिष्ट्वा घर्माम्बुना हिङ्गुसैन्धवाभ्यां युतां पिबेत्। नागरातिविषे मुस्तं शृङ्गीं कर्कटकस्य च हरीतकीं शटीं चैव तेनैव विधिना पिबेत्। तैलभृष्टं च पिप्पल्याः कल्काक्षं ससितोपलं पिबेद्वा श्लेष्मकासघ्नं कुलत्थरसंयुतम्। कासमर्दाश्वविड्भृङ्गराजवार्ताकजो रसः सक्षौद्रः कफकासघ्नः सुरसस्यासितस्य च। देवदारुशटीरास्ना कर्कटाख्या दुरालभा पिप्पलीनागरं मुस्तं पथ्या धात्रीसितोपलाः। मधुतैलयुता वेतौ लेहौ वातानुगे कफे पिप्पलीमूलै चित्रको हस्ति पिप्पली। पथ्या तामलकी धात्री भद्रमुस्ता च पिप्पली देवदार्वभया मुस्तं पिप्पली विश्वभेषजम्। विशाला पिप्पली मुस्तं त्रिवृता चेति लेहयेत् चतुरो मधुना लेहान् कफकासहरान् भिषक्। सौवर्चलाभया धात्री पिप्पलीक्षारनागरं चूर्णितं सर्पिषा वात कफकासहरं पिबेत्। दशमूलाढके प्रस्थं घृतस्याक्षसमैः पचेत् पुष्कराहुवशटीबिल्वसुरसव्योषहिङ्गुभिः। पेयानुपानं तत्पेयं कासे वातकफात्मके श्वासरोगेषु सर्वेषु कफवातात्मकेषु च इति दशमूलादिघृतम्। समूलफलपत्रायाः कण्टकार्या रसाढके घृतप्रस्थं बलाव्योष विडङ्गशटीचित्रकैः। सौवर्चलयवक्षार पिप्पलीमूलपौष्करैः वृश्चिरबृहती पथ्या यवानी दाढिमर्धिभिः। द्राक्षा पुनर्नवा चव्य दुरालम्भाम्लवेतसैः शृङ्गी तामलकी भार्गी रास्ना गोक्षुरकैः पचेत्। कल्कैस्तत्सर्वकासेषु हिक्काश्वासेषु शस्यते कण्टकारी घृतं ह्येतत्
कफव्याधिनिसूदनम् इति कण्टकारी घृतम्। कुलत्थरसयुक्तं वा पैञ्चकोलश्रुतं घृतं पाययेत् कफजे कासे हिक्काश्वासे च शस्यते इति कुलत्थादिघृतम्। धूमांस्तानेव दद्याच्च ये प्रोक्ता वातकासिनां कोशातकीफलान्मध्यं पिबेद्वा समनः शीलम्। तमकः कफकासे तु स्याच्चेत् पित्तानुबन्धजः पित्तकासक्रियान् तत्र यथावस्थं प्रयोजयेत्। वाते कफानुबन्धे तु कुर्यात् कफहरीं क्रियां पित्तानुबन्धयोर्वातकफयोः पित्तनाशिनीम्। आर्द्रे विरूक्षणं शुष्के स्निग्धं वातकफात्मके कासेन्नपानं कफजे सपित्ते तिक्तसंयुतम् इति कफजकासचिकित्सा। कासमात्ययिकं मत्वा क्षतजं त्वरया जयेत् मधुरैर्जीवनीयैश्च बलमांसविवर्धनैः। पिप्पलीमधुकं पिष्टं कार्षिकं ससितोपलं प्रास्थिकं गव्यमाजै च क्षीरमिक्षुरसस्तथा। यवगोधूममृद्विका चूर्णमामलकाद्रसः तैलं च प्रसृतांशानि तत्सर्वं मृदुनाग्निना। पचेल्लेहं घृतक्षौद्रयुक्तः स क्षतकासः श्वासहृद्रोगकार्ष्येषु हितो वृद्धेल्परेतसि। क्षतकासाभिभूतानां वृत्तिः स्यात् पित्तकासिकी क्षीरसर्पिर्मधुप्राया संसर्गे तु विशेषणम्। वातपित्तार्दितेऽभ्यङ्गो गात्रभेदे घृतैर्हितः तैलैर्मारुतरोगघ्नैः पीड्यमाने च वायुना। हृत्पार्श्वार्तिषु पानं स्याज्जीवनीयस्य सर्पिषः सदाहङ्कासिनो रक्तं ष्ठीवतः सबले नले। मांसोचितेभ्यः क्षामेभ्यो लावादीनां रसाहिताः तृष्णार्तानां पयश्चागं शरमूलादिभिः श्रुतम्। रक्ते स्रोतोभ्य आस्याद्वाप्यागते क्षीरजं घृतं नस्यं पानं यवागूर्वा श्रान्ते क्षामे हतानले। स्तम्भायामेषु महतीं मात्रां वा सर्पिषः पिबेत् कुर्याद्वा वातरोगघ्नं पित्तरक्ताविरोधि यत्। निवृत्ते क्षतदोषे तु कफे वृद्ध उरः क्षते दाल्यते कासिनो यस्य स धूमान्ना पिबेदिमान्। द्वे मेदे मधुकं द्वे च बले तैः क्षौमलक्तकैः वर्तितैर्धूममापीय जीवनीयघृतं पिबेत्। मनःशिलापलाशाजगन्धात्वक्षीरिनागरैः भावयित्वा पिबेत् क्षौममनुचेक्षुगुडोदकम्। पिष्ट्वा मनःशिलान् तुल्यामार्द्रया वटशुङ्गया ससर्पिष्कं पिबेद्धूमं तित्तिरिप्रतिभोजनम्। भावितैः जीवनीयैर्वा कुलिङ्गाण्डरसायुतैः क्षौमं धूमं पिबेत् क्षीरैः श्रुतैः चायो गुडैरनु इति क्षतजकासचिकित्सा। सम्पूर्णरूपं क्षयजन् दुर्बलस्य विवर्जयेत् नवोत्थितं बलवतः प्रत्याख्यायाचरेत् क्रियां। तस्मै ब्रूहणमेवादौ कुर्यादग्नेश्च दीपनं बहुदोषाय सस्नेहं मृदु दद्याद्विरेचनम्। शम्पाकेन त्रिवृतया मृद्वीकारसयुक्तया तिल्वकस्य कषायेण विदारीस्वरसेन च। सर्पिः सिद्धं पिबेद्युक्त्या क्षीणदेहो विशोधनं हितं तद्देहबलयोरस्य संरक्षणं मतम्। पित्ते कफे च संक्षीणे परिक्षीणेषु धातुषु घृतं कर्कटकी क्षीर द्विबलासाधितं पिबेत्। विदारीभिः कदम्बैर्वा तालसस्यैस्तथा श्रुतं
घृतं पयश्च मूत्रस्य वैवर्ण्ये कृच्छ्रनिर्गमे शूने सवेदने मेढ्रे पायौ सश्रोणिवंक्षणे घृतमण्डेन मधुनानुवास्यो मिश्रकेण वा जाङ्गलैः प्रतिभुक्तस्य वर्तकाद्या बिलेशयाः क्रमशः प्रसहाश्चैव प्रयोज्याः पिशिताशिनः औष्ण्यात् प्रमाथिभावाच्च स्रोतोभ्यश्चावयन्ति ते कफं शुद्धैश्च तैः पुष्टिं कुर्यात् सम्यग् वहन् रसः द्विपञ्चमूली त्रिफला चविका भार्गिचित्रकैः कुलत्थपिप्पलीमूलपाठाकोलयवैर्जले श्रुतैर्नागरधुःस्पर्शा पिप्पलीषटिपौष्करैः कल्कैः कर्कटशृङ्ग्या च समैः सर्पिर्विपाचयेत् सिद्धेऽस्मिंश्चूर्णितौ क्षारौ द्वौ पञ्चलवणानि च दत्त्वा युक्त्या पिबेन्मात्रां क्षयकासनिपीडितः इति द्विपञ्चमूलादिघृतम् गुडूचीं पिप्पलीं मूर्वां हरिद्रां श्रेयसीं वचां निदिग्धिकां कासमर्दं पाठाञ् चित्रकनागरम् जले चतुर्गुणे पक्त्वा पादशेषेण तत्समं सिद्धं सर्पिः पिबेद्गुल्म श्वासार्तिक्षयकासनुत् इति गुडूच्यादिघृतम् कासमर्दाभयामुस्तपाठाकट्फलनागरैः पिप्पलीकटुका द्राक्षा काश्मर्यसुरसैस्तथा अक्षमात्रैर्घृतप्रस्थं क्षीरद्राक्षारसाढके पचेच्छोषज्वरप्लीह सर्वकासहरं शिवम् धात्रीफलैः क्षीरसिद्धैः सर्पिर्वाप्यवचूर्णितं द्विगुणे दाडिमरसे विपक्वं व्योषसंयुतं पिबेदुपरि भक्तस्य यवक्षारघृतन्नरः पिप्पलीगुडसिद्धं वा छागक्षीरयुतं घृतम् एतान्यग्निविवृद्ध्यर्थं सर्पींषि क्षयकासिनां स्युर्दोषबद्धकोष्ठोरः स्रोतसाञ्च विशुद्धये हरितकीर्यवक्वाथ द्व्याढके 20 पचेत् स्विन्नामृदित्वा तास्तस्मिन् पुराणं गुडषट्पलम् दद्यान्मनःशिलाकर्षं कर्षार्धं च रसाञ्जनात् कुडवार्धं च पिप्पल्याः सलेहः श्वासकासनुत् इति हरितकीलेहः श्वाविधः सूचयो दग्धाः सघृतक्षौद्रशर्कराः श्वासकासहरा बर्हि पादौ वा क्षौद्रसर्पिषा एरण्डपत्रक्षारं वा व्योषतैलगुडान्वितं लीह्यादेतेन विधिना सुरसैरण्डपत्रजम् द्राक्षापद्मकवार्ताकपिप्पलीः क्षौद्रसर्पिषा लीह्यात्र्यूषणचूर्णं वा पुराणगुडसर्पिषा चित्रकं त्रिफलाजाजी कर्कटाख्या कटुत्रिकं द्राक्षाञ्च क्षौद्रसर्पिर्भ्यां लीह्यादद्याद्गुडेन वा पद्मकं त्रिफलां व्योषं विडङ्गं सुरदारु च बलां रास्नाञ्च तुल्यानि सूक्ष्मचूर्णानि कारयेत् सर्वैरेभिः समैश्चूर्णैः पृथक् क्षौद्रं घृतं सितां विमथ्य लेहयेल्लेहं सर्वकासहरं शिवम् जीवन्तीं मधुकं पाठान् त्वक्षीरीं त्रिफलां षटीं मुस्तैले पद्मकं द्राक्षान् द्वे बृहत्यौ वितुन्नकम् सारिवां पौष्करं मूलं कर्कटाख्यां रसाञ्जनं पुनर्नवाल्लोहरजस्त्रायमाणां यवानिकाम् भार्गीं तामलकीं वृद्धिं विडङ्गं धन्वयासकं क्षारचित्रकचव्याम्लवेतसव्योषदारु च चूर्णीकृत्य समांशानि लेहयेत् क्षौद्रसर्पिषा चूर्णात् पाणितलं पञ्च कासानेतद्व्यपोहति इति पद्मकादिलेहः
लीह्यान्मरिचचूर्णं वा सघृतक्षौद्रशर्करं बदरीपत्रकल्कं वा घृतभृष्टं ससैन्धवम् स्वरभेदे च कासे च लेहमेतं प्रयोजयेत् पत्रकल्कं घृतैर्भृष्टं तिल्वकस्य सशर्करम् पेयाचोत्कारिकाच्छर्दी त्रुट्कासामातिसारनुत् गौरसर्षपगण्डीरविडङ्गव्योषचित्रकान् साभयान् साधयेत्तोये यवागून् तेन चाम्भसा ससर्पिर्लवणाङ्कासे हिक्काश्वासे सपीनसे पाण्ड्वामये क्षये शोथे कर्णशूले च दापयेत् कण्टकारी रसे सिद्धो मुद्गयूषः सुसंस्कृतः स गौरामलकः साम्लः सर्वकासभिषग्जितं वातघ्नौषधनिष्क्वाथं क्षीरंयूषान् रसानपि वैष्किरप्रतुदान् बैलान् दापयेत् क्षयकासिने क्षतकासे च ये धूमाः सानुपाना निदर्शिताः क्षयकासेऽपि तानेव यथावस्थं प्रयोजयेत् दीपनं ब्रूहणैश्चैव स्रोतसाञ्च विशोधनं व्यत्यासात् क्षयकासिभ्यो बल्यं सर्वं हितं भवेत् सन्निपातभवोऽप्येष क्षयकासः सुदारुणः सन्निपातहितं तस्मात् सदा कार्यं भिषग्जितम् दोषानुबलयोगाच्च हरेद्रोगबलाबलं कासेष्वेषु गरीयांसं जानीयादुत्तरोत्तरम् भोज्यं पानानि सर्पींषि लेहाश्च सहपानकैः क्षीरं सर्पिर्गुडाधूमाः कासभैषज्यसङ्ग्रहः तत्र श्लोकः संख्यानिमित्तं रूपाणि साध्यासाध्यत्वमेव च कासानां भेषजं प्रोक्तं गरीयस्त्वं च कासिनः इत्यग्निवेशकृते तन्त्रे चरकप्रतिसंस्कृते अप्राप्ते दृढबलसम्पूरिते चिकित्सास्थाने कासचिकित्सितं नाम 18 अध्यायः।